अभीष्टा मयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वशिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरंगमामवो यस्य क्षयाय जिन्वथ आपो जनयथा चनः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधुनां पापेभ्यश्च प्रतिग्रह यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमो सुमते नमः इन्द्राय नमो वरुणाय नमो वारुण्यै नमोद्भयः यत्पाङ्गक्रूरं यद्मेध्यं यच्छान्तं तत्पगच्छतात् अत्याशनादतिपानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो इमं मे गंगे यमुने सरस्वती श्रुतुत्री स्तोम हुंसचता परुष्णिया असिक्निया मर्द वृधे वितस्तयार्जिकिये श्रुणुह्या सुषोमया ऋतंच सत्यंचाभिद्धा तपसो धजायत ततो रात्रि रजायत ततः समुद्रो अर्णव संवत्सरो अजायत अहो रात्राणि विदधत् विश्वस्य मिषतो वशी सूर्या चंद्रमसौ धाता यथा पूर्वमकल्पयत दिवञ्च पृथिवीञ्चान्तरिक्षमथो सुवः यत् पृथिव्या धूम्रजस्वमान्तरिक्षे विरोदसी इमा तदापो वर्ण पुनात्वघमर्षणः पुनन्तु वसवः पुनातु वर्ण पुनात्वघमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृतां लोकानेष मृत्योर्हिरण्मयाम् द्यावा पृथिव्योर्हिरण्मया घुंस घुंषित घुंसुवः घुंशिषाधी आद्रं ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जुहोमि स्वाहा अकार्यकार्यवकीर्णिस्तेनो भृणः पवित्रे अधिसानो अव्ये बृहत् सोमो वावृधे सुवान इन्दुः ओ
शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च नः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रह यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमो सुमते नमः इन्द्राय नमो वरुणाय नमो वारुण्यै नमोद्भयः यत्पाङ्गक्रूरं यद्मेध्यं यच्छान्तं तत्पगच्छतात् अत्याशनादतिपानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो पुण्यकृतां लोकानेश मृत्योर्हिरण्मयाम् द्यावा पृथिव्योर्हिरण्मया घुंस घुंषित घुंसुवः सनस्सुवस्स घुंषिषाधि आर्द्रं ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि